नृणामपुध्यापि नृणामपुध्यापि मुकुन्दकीर्तनं मुकुन्दकीर्तनं दहत्यघौघान् दहत्यघौघान् महिमास्य तादृशः महिमास्य तादृशः यथाग्निरेधांसि यथाग्निरेधांसि यथौषधं गदान् यथौषधं गदान् इति प्रभो त्वत्पुरुषा बभाषिरे त्वत्पुरुषा बभाषिरे. Now again let us repeat. नृणामपुध्यापि नृणामपुध्यापि मुकुन्दकीर्तनं मुकुन्दकीर्तनं दहत्यघौघान् दहत्यघौघान् महिमास्य तादृशः महिमास्य तादृशः यथाग्निरेधांसि यथाग्निरेधांसि यथौषधं गदान् यथौषधं गदान् इति प्रभो त्वत्पुरुषा बभाषिरे त्वत्पुरुषा बभाषिरे. Now let us sing line by line slowly. नृणामपुध्यापि मुकुन्दकीर्तनं नृणामपुध्यापि मुकुन्दकीर्तनं दहत्यघौघान् महिमास्य तादृशः महत्यघौघान् महिमास्य तादृशः यथाग्निरेधांसि यथौषधं गदान् यथाग्निरेधांसि यथौषधं गदान् इति प्रभो त्वत्पुरुषा बभाषिरे इति प्रभो त्वत्पुरुषा बभाषिरे. Now again let us sing line by line slowly. नृणामपुध्यापि मुकुन्दकीर्तनं नृणामपुध्यापि मुकुन्दकीर्तनं दहत्यघौघान् महिमास्य तादृशः महत्यघौघान् महिमास्य तादृशः यथाग्निरेधांसि यथौषधं गदान् यथाग्निरेधांसि यथौषधं गदान् इति प्रभो त्वत्पुरुषा बभाषिरे इति प्रभो त्वत्पुरुषा बभाषिरे. Now let us sing the full sloka slowly. नृणामपुध्यापि मुकुन्दकीर्तनं दहत्यघौघान् महिमास्य तादृशः यथाग्निरेधांसि यथौषधं गदान् इति प्रभो त्वत्पुरुषा बभाषिरे. Now again let us repeat the full sloka. नृणामपुध्यापि मुकुन्दकीर्तनं दहत्यघौघान् महिमास्य तादृशः यथाग्निरेधांसि यथौषधं गदान् इति प्रभो त्वत्पुरुषा बभाषिरे.
And now let us practice how we should sing in the Parayanams. This version will be little bit faster, okay? नृणामपुध्यापि मुकुन्दकीर्तनं दहत्यघौघान् महिमास्य तादृशः यथाग्निरेधांसि यथौषधं गदान् इति प्रभो त्वत्पुरुषा बभाषिरे. सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्द. गुरुवायूरप्पा चरणम्.